परित्रयं नमस्कृत्य तदुक्ते परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे स्तुत्वसन्धेः सूत्रद्वयं दृष्टं। स्तोः स्तुना स्चुः तस्य अपवादसूत्रं शात्। अग्रिमं सूत्रं ष्टुनाष्टुः ष्टुत्वसन्धि विधायकं सूत्रं तस्य बाधकसूत्रद्वयं। स्तोः इति अनुवृत्तमस्ति। अतः स्तोः ष्टुना योगे ष्टुः स्यात्। ष्टुना इति तृतीया विभक्तिः, अतः योगे इति लिखितमस्ति। एवञ्च स्तुः स्तोः षष्ठी स्तोः स्थाने ष्टुना योगे एवञ्च ष्टुः पूर्वं भवितुमर्हति अथवा परं भवितुमर्हति। तदा स्तोः स्थाने ष्टुः भवति। उदाहरणानि। रामश्षष्ठः, रामः षष्ठः। रामस् इति अस्ति, रामस् षष्ठः। इदानीं स्तोः अत्र सकारः वर्तते। ष्टुना योगे ष्टुः षकारः। स्तोः ष्टुना योगे ष्टुः स्यात् एवञ्च सकारस्य स्थाने षकारः भवेत्। अतः रामश्षष्ठः इति रूपम्। द्वितीयम् उदाहरणं रामष्टीकते। अत्र टीकते इति क्रियापद तिङन्तं रूपं गच्छति इत्यर्थः। रामः गच्छति इत्यर्थे रामः टीकते। अत्र अपि रामस् टीकते। स्तोः सकारः अस्ति। स्तोः ष्टुना योगे पूर्वं षकारस्य उदाहरणं दत्तं रामषष्ठः इत्यत्र। ष्टुना इत्यत्र टवर्गः अस्ति, अतः टकारस्य उदाहरणम् अस्मिन् उदाहरणे वर्तते। स्तोः ष्टुना योगे अस्मिन् उदाहरणे टकारेण योगे ष्टुः स्यात् एवञ्च सकारः अस्ति, तस्य स्थाने षकारः। रामष्टीकते इति रूपम्। तृतीयम् उदाहरणं पेष्टा। पिषु इति धातोः रूपम्। इदं कृदन्तं रूपं। कृ धातोः कर्ता इति भवति। एवं पिष धातोः पेष्टा इति रूपं भवति। पेष्टा इत्यस्ति। अत्र स्तोः अस्मिन् उदाहरणे तकारः परः अस्ति। पूर्वं यत् उदाहरणद्वयं दत्तम्, उभयत्रापि पूर्वमासीत्। स्तुः पूर्वमासीत्। अत्र स्तोः पूर्वं षकारः अस्ति।
तथा पूर्वस्मिन् उदाहरणे स्तोः परः ष्टुः आसीत्। अत्र स्तोः पूर्वं षकारः वर्तते। स्तोः अस्मिन् उदाहरणे तकारः अस्ति। स्तोः ष्टुना योगे, अत्र षकारेण योगः अस्ति। ष्टुना योगे ष्टुः स्यात्। ष्टुः तकारः अस्ति इति कारणात् टवर्गस्य वर्णः आदिश्येत। तकारः वर्गस्य प्रथमः वर्णः, अतः टवर्गस्य प्रथमः वर्णः टकारः आदिश्यते। टा इति रूपं सिद्धं। पेष् टा पेष्टा। अस्तु, चतुर्थम् उदाहरणं तट्टीका। तस्य टीका। अत्र तद् इति प्रातिपदिकं। तद् टीका। स्तोः, अत्र दकारः अस्ति, तवर्गे विद्यमानः वर्णः। स्तोः ष्टुना योगे टकारः वर्तते। ष्टुना योगे ष्टुः स्यात्। दकारः तृतीयः वर्णः वर्गस्य, अतः टवर्गस्य तृतीयः वर्णः आदिश्येत। एवञ्च तड् टीका इति भवति। तड् टीका। इदानीम् अग्रे एकं सूत्रमस्ति, ह्यः अपि पाठे उक्तवान्। खरी च इति। खरी च इति सूत्रम् सन्धिप्रकरणे अस्ति, उत्तरत्र तस्य विवरणं वर्तते। खरी च इति सूत्रम्। अनेन सूत्रेण खरि परे वर्गस्य प्रथमः वर्णः आदिश्यते। अत्र टकारः अयं खर्वर्णः। खरि परे प्रथमः वर्ण, वर्गस्य प्रथमः वर्णः डकारः अस्ति। डकारः टवर्गे अस्ति, एवञ्च प्रथमः वर्णः टकारः भवति। अतः डकारस्य स्थाने टकारः आदिश्यते। इदानीं तट् टीका तट्टीका इति रूपं सिद्धम्। अस्तु, तद् टीका ष्टुनाष्टुः इत्यनेन डकारस्य स्थाने डकारः तड् टीका। ततः खरि च इति सूत्रेण वर्गस्य प्रथमः वर्णः आदिश्यते। तट्टीका इति रूपम्। पञ्चमम् उदाहरणं चक्रिन् ढौकसे। अत्रापि ढौकृ गतौ इति धातुः, एवञ्च गच्छसि इत्यर्थः। चक्रिन् ढौकसे। स्तोः, अत्र नकारः वर्तते, तवर्गे विद्यमानः। स्तोः ष्टुना योगे ढकारः अस्ति, ष्टुः। स्तोः ष्टुना योगे ष्टुः स्यात्। नकारस्य स्थाने टवर्गस्य पञ्चमः वर्णः आदिश्येत, स च नकारः। अतः चक्रिन् ढौकसे इति रूपं सिद्ध्यति।
अस्तु एवं एवम् अन्यान्यपि उदाहरणानि बहूनि वर्तन्ते। अस्य उदाहरणम् उड्डयनम् इति प्रसिद्धम्। उद्डयनं ष्टुत्वेन दकारस्य डकारे उड्डयनम् इति रूपं भवति। इष्टम् इति वदामः। इष्टम् इत्यत्र इष इति धातुः, तम् इति प्रत्ययस्य रूपम्। इष तम्। अत्र ष्टुत्वेन तकारस्य टकारः भवति इष्टम् इति सिद्ध्यति। एवं नष्टम् इत्यत्रापि नष्टम् नष्टम्। अस्तु एतादृशानि बहूनि रूपाणि ष्टुत्व संध्या सिद्ध्यन्ति। तद् टीका पुनः एकवारं वदतु इति पृष्टम्। तद् तस्य टीका इति अत्र विग्रहवाक्यम्। एवञ्च प्रक्रियारम्भः कुतः भवति तद् इत्येव लिखामि। समासः अस्ति, समासस्य विषये इदानीं चिन्ता मास्तु। अतः तद् टीका, ततः ष्टुनाष्टुः अनेन सूत्रेण स्तोः अत्र दकारः अस्ति। स्तोः ष्टुनायोगे टकारेण योगः, ष्टुः स्यात् एवञ्च दकारस्य स्थाने डकारः। तद् टीका इति सिद्धम्। इदानीम् अन्यदेकं सूत्रमस्ति इति मया उक्तं, तत्तु परम्। इदं तु अष्टमे अध्याये चतुर्थे पादे 41तमं सूत्रम्। खरीच इति अस्मिन्नेव अध्याये अस्ति। अष्टमे अध्याये चतुर्थे पादे 55। अतः परमस्ति इति कारणात् प्रथमं ष्टुनाष्टुः प्रवर्तते, ततः खरीच प्रवर्तते। त्रिपाद्यां क्रमशः सूत्राणां प्रवृत्तिः। अतः तद् टीका इदानीं खरीच, अतः डकारस्य स्थाने वर्गस्य प्रथमः वर्णः। डकारः टवर्गे अस्ति, अतः प्रथमः वर्णः टकारः। तट् टीका इदानीं तट्टीका इति रूपम्। अस्तु एवञ्च स्तोः ष्टुनायोगे ष्टुः स्यात्। रामषष्ठः रामष्टीकते पेष्टा तट्टीका चक्रेण्ढौकसे इत्येवं कानिचन उदाहरणानि दत्तानि। योगे कथम् आगतम् इति ह्यः अपि उक्तम्। अत्र तृतीया विभक्तिरस्ति ष्टुना इति। तृतीयायाः योगः इत्यर्थः। सप्तमी चेत् परे इत्यर्थः, पंचमी चेत् परस्य इत्यर्थः, एवं तृतीया विभक्तिः चेत् योगः इत्यर्थः। रामेण सह इति उच्यते। रामेण सह लक्ष्मणः गच्छति, लक्ष्मणेन सह रामः गच्छति किमपि। अत्र सह इति प्रयोगः क्रियते चेत् योगः इत्यर्थः लभ्यते। स एव अर्थः अत्रापि। ष्टुना योगे, ष्टुना इत्यस्ति, ष्टुना सह इति अर्थः, तदेव ष्टुना योगे इति लिखितम्। एवञ्च तृतीयायाः अयम् अर्थः। विधिसूत्रेषु तृतीया विभक्तिः अस्ति चेत् योगः इत्यर्थः। योगः चेत् पूर्वमपि भवितुमर्हति, परमपि भवितुमर्हति। सप्तमी चेत् परं भवेत्। इको यण् अचि, अच सप्तमी, अतः अचि परे इत्यर्थः। पञ्चमी चेत् तत् पूर्वं भवति, परस्य कार्यम्। उदाहरणम् अग्रे अस्ति, तदा वदामि। तृतीया विभक्तिश्चेत् पूर्वमपि भवितुमर्हति, परमपि भवितुमर्हति। अत्र अस्माभिः इदानीम् उदाहरणं दृष्टम्। पेष्टा इत्यत्र तकारः परमस्ति, षकारः पूर्वमस्ति। स्तोः ष्टुना योगः, अत्र षकारः पूर्वमस्ति। रामषष्ठः इत्यत्र षकारः परः अस्ति, सकारः पूर्वमस्ति। उभयथापि भवितुमर्हति, अयं योगः। अस्तु, तृतीयायाः अयम् अर्थः। एवञ्च व्याकरणसूत्रेषु, विधिसूत्रेषु तत्र आधिक्येन काः विभक्तयः भवन्ति इति काः विभक्तयः प्रयुज्यन्ते, सप्तमी विभक्तिः भवति।
पंचमी विभक्तिः भवति, प्रथमा विभक्तिः भवति, कदाचित् तृतीया विभक्तिः भवति, एवं षष्ठी विभक्तिः अस्ति। एतासां विभक्तीनां कश्चन अर्थः वर्तते। षष्ठी चेत् तस्य स्थाने, प्रथमा चेत् प्रायः सः आदेशः भवति, सप्तमी चेत् परे, तस्मिन् परे कार्यं भवति, पंचमी विभक्ति चेत् परस्य कार्यं भवति, एवं तृतीया विभक्ति चेत् पूर्वस्य परस्य उभयथापि तत्र सम्बन्धः भवितुमर्हति। अस्तु, अग्रिमं सूत्रं न पदान्तात् टोः अनाम्। इदम् अस्य बाधकं सूत्रं। यः सामान्यतः उक्तं पदान्तात् इति पंचमी, टोः इति पंचमी। एवञ्च पदान्तात् टोः टवर्गात् परस्य स्तोः ष्टुः न। पदान्तात् टोः इत्यस्ति, टवर्गः पदान्ते भवेत्, पदस्य अन्ते भवेत्। पदान्तात् टवर्गात् परस्य स्तोः ष्टुः न। इति सूत्रस्य अर्थः। पदान्तात् टोः स्तोः ष्टुः न इति। अनाम् इत्येकं पदम् अस्ति, तस्य अर्थम् अत्रैव पश्यामः। अनाम् इति पदमस्ति। अनाम् इति लुप्तषष्ठीकं पदम् इत्युक्तम्। न पदान्तात् टोः अनाम् इत्यस्ति। अनाम् इति प्रथमा विभक्तिः इति दृश्यते, किन्तु लुप्तषष्ठीकं पदम् इत्युच्यते। लुप्तषष्ठीकं नाम अनामः इति पदमिदं वस्तुतः। अनामः षष्ठी विभक्तिः, अनाम् इत्यस्य षष्ठी अनामः। अत्र षष्ठी लुप्ता अस्ति, अतः अनाम् इति अवशिष्यते। अनाम् षष्ठी प्रत्ययः अस् इति, अयं प्रत्ययः लुप्तः अस्ति, अतः अनाम् इति अवशिष्यते। एवञ्च लुप्तषष्ठीकं पदमिदम्। अनाम् इति षष्ठी विभक्तिः चेत् षष्ठ्यन्तं पदं किमस्ति अत्र सूत्रे नास्ति, किन्तु अनुवर्तते स्तोः इति। तस्य विशेषणं भवति इदानीं। स्तोः इत्यपि षष्ठी, अनामः इत्यपि षष्ठी, अतः विशेषणम् अनामः स्तोः। अत्र नाम इति कश्चन प्रत्ययः। रामाणां, हरीणां, नदीनां सर्वत्रापि षष्ठी बहुवचने नाम इति प्रत्ययः दृश्यते। एवञ्च अनाम् इत्यनेन तत् न, तस्य न भवति इत्यर्थः। अत्र स्तो इदानीं स्तोः ष्टुः न भवति इत्यस्ति। पदान्तात् टवर्गात् परस्य स्तोः ष्टुः न इत्यस्ति। अयं निषेधः अस्य नास्ति। ष्टुः न भवति इति यः निषेधः, सः निषेधः नामः नास्ति। अर्थात् नाम इति प्रत्ययस्य तु ष्टुः भवत्येव। एवञ्च किम् उच्यते अत्र पश्यन्तु, स्तोः इत्युक्तं। स्तोः ष्टुः न।
इति निषेधः कृतः। स्तोः ष्टुः न भवति इति निषेधः। किन्तु नाम प्रत्यये अपि न प्रत्यये नकारः अस्ति। नकारः तवर्गे एव अन्तर्भवति। किन्तु अस्य नकारस्य ष्टुत्वं भवत्येव पदान्तात् टवर्गात्। नामः नकारः वर्तते चेत् तस्य ष्टुत्वं भवत्येव। नामं विहाय नामः अवयवः यः नकारः तस्य ष्टुत्वं भवति, अन्येषां ष्टुत्वं न भवति इति निषेधः। अस्तु, अतः वृत्तिं पठन्ति चेत् पदान्तात् टवर्गात्, टवर्गः पदस्य अन्ते भवेत्, पदान्तात् टवर्गात् परस्य अनामः स्तोः, नाम प्रत्ययस्य अवयवः यः नकारः तद्भिन्नस्य, तस्य तु भवत्येव, अतः तद्भिन्नस्य स्तोः ष्टुः न स्यात्, ष्टुः न भवति। एवञ्च किं सिद्धं, पदान्ते टवर्गः भवेत्, तस्मात् स्तुः भवेत्, सकारः अथवा टवर्गः, तस्य ष्टुत्वं न भवति। किन्तु नाम प्रत्ययः वर्तते चेत्, पदान्तात् टवर्गात् नाम इति प्रत्ययः अस्ति चेत् तस्य तु ष्टुत्वं भवत्येव इति अस्य सूत्रस्य अर्थः। उदाहरणं पश्यामः। षट् सन्तः इति उदाहरणम् एकं दत्तम्। अत्र षट् इति एकं पदं, संख्याबोधकं पदं, पदान्तात् टवर्गात् परस्य, पदान्ते अत्र टवर्गः अस्ति, टकारः, पदान्तात् टवर्गात् परस्य स्तोः, अस्मिन् उदाहरणे सकारः वर्तते, स्तोः ष्टुः न स्यात्, एवञ्च सकारस्य स्थाने षकारः न भवति। द्वितीयम् उदाहरणं षट् ते इति। इदम् उदाहरणं तवर्गस्य उदाहरणं देयम्, अतः द्वितीयम् उदाहरणम् आनीतम्। स्तोः इत्यस्ति षट्, पदान्तात् टवर्गात् अनामः स्तोः, सकारस्य उदाहरणं दत्तं, तवर्गस्य उदाहरणं द्वितीयम्। षट् ते, अत्र पदान्तात् टवर्गात् तकारः वर्तते, अतः ष्टुत्वं न भवति। षट् ते इत्येव रूपम्। इदानीं प्रश्नः, पदान्तात् किम्? पदान्तात् टवर्गात् इत्युक्तम्। पदान्ते टवर्गः नास्ति चेत् किं भवति इति? पदान्ते टवर्गः नास्ति तर्हि ष्टुत्वं भवत्येव। किम् उदाहरणम्? अत्र एकम् उदाहरणं दत्तम्, ईट्टे इति। ईड् स्तुतौ इति कश्चन धातुः वर्तते। ईड् इति धातुः स्तुतिः इत्यर्थः। तस्मात् ते इति प्रत्ययः। अयं धातुः आत्मनेपदी, अतः ते इति प्रत्ययः भवति। ईड् ते। इदानीम् अयं डकारः पदस्य अन्ते नास्ति। किमर्थम्? ईड् इति पदं न, अयं कश्चन धातुः, अस्य पदसंज्ञा नास्ति। पदम् इति संज्ञा काचित्, सुबन्तं तिङन्तं पदं भवति प्रायः। ईड् इति तिङन्तं न, इदं सम्पूर्णं तिङन्तम्। ईड् ते, ते इति तिङ् प्रत्ययः,
अतः ईडते इति सम्पूर्णं तिङन्तम् इति वक्तुं शक्यते। केवलम् ईड् इति यः अंशः अस्ति, धातुः यः वर्तते, तस्य तु पदत्वं नास्ति। अतः पदस्य अन्ते डकारः नास्ति अत्र। तस्मात् पदान्तात् टवर्गात् एव निषेधः ष्टुत्वस्य। अत्र पदस्य अन्ते डकारः नास्ति इत्यतः ष्टुत्वस्य निषेधः नास्ति। तस्मात् तकारः यः अस्ति तस्य ष्टुत्वेन डकारः भवति। स्तोः अत्र तकारः, ष्टुना डकारेण योगे, ष्टुः अर्थात् तकारस्य स्थाने टकारः भवति। एवञ्च ईड् टे इति रूपं सिद्धम्। इदानीं पुनः खरीच वर्गस्य प्रथमः वर्णः, डकारः तृतीयः वर्णः, तस्य स्थाने वर्गस्य प्रथमः वर्णः टकारः आदिश्यते। अतः ईट् टे ईटे इति रूपम्। टकारः खर्, अतः खरि परे डकारस्य स्थाने टकारः। पदान्तात् किं, पदान्तात् इति किमर्थम् उक्तम्? पदस्य अन्ते यदि टवर्गः नास्ति तर्हि ष्टुत्वं भवत्येव। अग्रिमं टोः किं, पदान्तात् टवर्गात् इति उक्तम्। पदान्तात् षकारात् इति न उक्तम्। ष्टु खलु वर्तते, ष्टुत्वसन्धौ षकारः अपि अस्ति, किन्तु अस्मिन् सूत्रे तु पदान्तात् टवर्गात् इत्येव अस्ति। पदान्तात् ष्टोः इति नास्ति, षकारस्य ग्रहणम् अस्मिन् सूत्रे नास्ति। तर्हि षकारः पदान्ते अस्ति चेत् ष्टुत्वं भवत्येव। टवर्गस्य विषये एव अयं निषेधः, षकारस्य निषेधो नास्ति। अतः पदान्ते षकारः अस्ति चेत् ष्टुत्वं भवति। अतः उदाहरणं दीयते सर्पिष्टमम् इति। सर्पिष् घृतं, सर्पिः घृतं, सर्पिष् तमम्। अत्र सर्पिष् शब्दस्य पदत्वम् अस्ति। अयं तद्धितप्रत्ययः तमम् इति, सुबन्तात् तद्धितप्रत्ययाः भवन्ति। अतः अस्य पदसंज्ञा वर्तते। एवञ्च पदस्य अन्ते षकारः अस्ति। अनेन सूत्रेण पदान्तात् टवर्गात् स्तोः ष्टुत्वं निषिध्यते। अत्र तु पदान्ते षकारः अस्ति, अतः अत्र निषेधः न प्रवर्तते। तस्मात् तकारस्य स्थाने टकारः भवति, सर्पिष्टमम् इति रूपं सिद्ध्यति। अस्तु, एवञ्च पदान्तात् टवर्गात् एव अयं निषेधः। पदान्तात् षकारात् स्तोः विषये अयं निषेधः न प्रवर्तते। तस्मात् सर्पिष्टमम् इति रूपं सिद्ध्यति। इदानीं अनाम् इति पदमस्ति सूत्रे। अनामः इति लुप्तषष्ठीकं पदम् इति उक्तम्। अत्र एकं वार्तिकं वर्तते।
अनेन वार्तिकेन किमुच्यते इति चेत् न पदान्तात् टोः अनामित्युक्तं, किन्तु अनामिति एकतः नाम प्रत्ययस्य ष्टुत्वं भवत्येव इत्युक्तं। न केवलं नामः ष्टुत्वं भवति, अन्येषामपि ष्टुत्वं भवति। केषां ष्टुत्वं भवति? अनां नवति नगरीणाम् इति वाच्यम्। एवञ्च सूत्रे अनामित्येव न, अनां नवति नगरीणाम् इति कर्तव्यम्। न पदान्तात् टोः अनां नवति नगरीणाम् इति वक्तव्यम्। अतः नामः ष्टुत्वं भवति इति केवलम् उक्तं पाणिनिना, नवति शब्दस्य नगरी शब्दस्य अपि ष्टुत्वं भवति इति योजनीयम् इति वार्तिकाचार्यः कात्यायनः मन्यते। अतः अयं निषेधः, ष्टुत्वं न भवति इति निषेधः स्थानत्रये न प्रवर्तते। नामः अवयवः यः नकारः तस्य ष्टुत्वं भवति। नवति शब्दस्य नकारस्य स्थाने अपि ष्टुत्वं भवति। नगरी शब्दस्य नकारस्य स्थाने अपि ष्टुत्वं भवति। एतेषु त्रिषु अयं निषेधः न प्रवर्तते इति किञ्चित् परिष्कारः अत्र कृतः। इदानीं क्रमशः त्रयाणामपि उदाहरणानि प्रदर्शयन्ति। प्रथमम् उदाहरणं नाम इत्यस्य, षण्णाम् इति उदाहरणं दत्तम्। शश इति शब्दः नाम इति षष्ठ्यां बहुवचने प्रत्ययः, षष् इति प्रातिपदिकं, षट् इति प्रथमाविभक्तौ, षष्ठ्यां बहुवचने शश नाम। इदानीं षकारः अस्ति, अतः झलां जशोन्ते इति सूत्रं पूर्वम् अधीतमस्ति अस्माभिः। तेन सूत्रेण जश्वर्णः आदिश्यते। षकारस्य उच्चारणस्थानं ऋटुरषाणां मूर्धा, अतः षकारस्य स्थाने जश्वर्णेषु ज ब ग ड द एतेषु कः भवति इति प्रश्ने डकारः भवति। किमर्थं? डकारस्यापि उच्चारणस्थानं मूर्धा, अतः षकारस्य स्थाने डकारादेशः झलां जशोन्ते इति सूत्रेण। अत्र प्रश्नः भवितुमर्हति, पदत्वं कथं? पदान्ते इत्युक्तम्, इदं सूत्रं पदान्तात् प्रवर्गात् इति वर्तते। एवञ्च अस्य षड् इत्यस्य पदत्वं भवेत् अथवा शश इत्यस्य पदत्वं भवेत्, किन्तु सुप्तिङन्तं पदम् इति सूत्रेण अत्र पदसंज्ञा भवितुं नार्हति। किमर्थं पदसंज्ञा न भवति? नाम इति सुप्रत्ययः, सुबन्तं किं भवति? शश नाम इति सम्पूर्णं सुबन्तं, केवलं शश इति सुबन्तं न, तत्तु प्रातिपदिकम्। अतः सुप्तिङन्तं पदम् इति सूत्रेण अत्र पदसंज्ञा न भवति। तर्हि कथमत्र पदसंज्ञा इति चेत् अन्यदेकं सूत्रमस्ति, स्वादिषु असर्वनामस्थाने इति। अर्थं पश्यन्तु, सामान्यतः अत्र वदामि, एतत् सूत्रं सुबन्तप्रकरणे वर्तते, प्रक्रियाकाले अपेक्षितं भवति। स्वादिषु असर्वनामस्थाने, स्वादिष्वसर्वनामस्थाने इति सूत्रम्। इति पदसंज्ञाविधायकम् अन्यदेकं सूत्रम् अस्ति। सुप्तिङन्तं पदम् इति प्रसिद्धं सूत्रं, सुबन्तं तिङन्तं पदम् इति। अन्यदपि सूत्रं वर्तते, स्वादिषु असर्वनामस्थाने इति। तेन सूत्रेण अत्र एतस्य विवरणम् इदानीं न करोम्यहं, किन्तु अनेन सूत्रेण नाम प्रत्यये परे शश इत्यस्य पदसंज्ञा भवति। शश इत्यस्य एव पदसंज्ञा इदानीम्, एतस्य पदसंज्ञा नाम प्रत्यये परे
षष् इत्यस्य पदसंज्ञा लभ्यते। केन सूत्रेण लभ्यते? स्वादिषु असर्वनामस्थाने इति सूत्रेण पदसंज्ञा। एवञ्च षष् इति पदम्। अतः छलां दशोऽन्ते पदान्ते छलां दशः स्युः। षकारः पदस्य अन्ते अस्ति, अतः षकारस्य स्थाने डकारः भवति। षड् नाम इति रूपं सिद्धम्। इदानीं पदान्तात् टवर्गात् डकारः टवर्गे अन्तर्भवति, पदस्य अन्ते अस्ति, षड् इति पदम्। पदान्तात् टवर्गात् परस्य स्तोः नकारः टवर्गे अन्तर्भवति, तस्य ष्टुत्वनिषेधः प्राप्तः, किन्तु अनामः इति उक्तत्वात् अत्र सः निषेधः न प्रवर्तते, अतः अत्र ष्टुत्वं भवति। एवञ्च नकारस्य स्थाने ष्टुत्वेन णकारः टवर्गस्य पञ्चमः वर्णः, अतः नाम इति रूपं सिद्धम्। षड् नाम। इदानीं ह्यः एकं सूत्रं दर्शितं, यरः अनुनासिके अनुनासिकः वा इति अत्र अग्रिमे पृष्ठे वर्तते। तेन सूत्रेण अनुनासिके परे णकारः अनुनासिकः, तस्मिन् परे अनुनासिकः भवति, पूर्वस्य अनुनासिकः आदिश्यते। डकारस्य स्थाने अनुनासिकः चेत् तस्य वर्गस्य पञ्चमः वर्णः, अतः णकारः। एवञ्च षण् इति रूपं षण् नाम षण्णाम् इति सिद्ध्यति। अस्तु। एवञ्च शशु इति प्रातिपदिकं, नाम इति षष्ठी बहुवचनप्रत्ययः। स्वादिषु असर्वनामस्थाने इति सूत्रेण नाम प्रत्यये परे षष् इत्यस्य पदसंज्ञा अस्ति, अतः झलां दशोऽन्ते इति सूत्रेण षकारस्य स्थाने डकारः भवति। किमर्थं डकारः एव भवति? षकारस्य उच्चारणस्थानं मूर्धा, डकारस्यापि उच्चारणस्थानं मूर्धा, अतः डकारः आदिश्यते। च षड् नाम इति स्थिते इदानीम् अनामः इति उक्तत्वात् नामः यः नकारः तस्य विषये ष्टुत्वनिषेधः नास्ति, अतः ष्टुत्वे कृते नकारस्य स्थाने नकारः षड् नाम इति स्थिते। अनुनासिकः अयम् इत्यतः यरः अनुनासिके अनुनासिकः वा इति सूत्रं। तत्र प्रत्यये परे नित्यं भवति, तत्र पश्यामः अग्रे अस्ति तत् सूत्रं। तेन सूत्रेण अत्र डकारस्य स्थाने णकारे कृते षण्णाम् इति रूपं सिद्ध्यति। अस्तु। इति एकम् उदाहरणम्। अनामः उदाहरणं दत्तं, किन्तु अनाम नवति नगरीणाम् इति परिष्कारः कृतः अत्र, अतः अनयोः अपि उदाहरणम् इदानीं दर्शनीयम् अग्रे अस्ति, नवति शब्दस्य नगरी शब्दस्य च। अनामिति पदस्य सूत्रे वार्तिके च द्विरुक्तिः किमर्थम् इति प्रश्नः कृतः। अनामिति पदं सूत्रे अस्ति, अनामिति पदं निवार्य अनाम्नवति नगरीणाम् इति वाच्यम् इति वक्तव्यम् इति अत्र उक्तम्। एवञ्च द्विरुक्तिः न, तत्पदं निवारयतु, इदं पदं योजयतु, अनाम्नवति नगरीणाम् इति पदं योजयतु इति अत्र उच्यते। अतः किं कर्तव्यं? न पदान्तात् टोः अनाम्नवति नगरीणाम् इत्येवं वक्तव्यम् इति अर्थः भवति। इद षण्णाम् इति उदाहरणं समाप्तं। षण्णवतिः इति नवति शब्दस्य उदाहरणम्। षडधिका नवतिः 96, षडधिका नवतिः षण्णवतिः। अत्रापि शश इत्येव शब्दः, शश, किन्तु अत्र समासः अस्ति, नवतिः इदानीं शश इत्यस्य पदत्वम् अस्त्येव। किमर्थं? षडधिका नवतिः इति मया विग्रहवाक्यं प्रदर्शितम्। इदं समस्तं पदं,
समस्तं पदम् इति कारणात् सुबन्तानाम् एव समासः भवति। अतः सुबन्तत्वात् सुप्तिङन्तं पदम् इत्यनेनैव पदसंज्ञा अस्ति अस्य। किन्तु विभक्तिः न दृश्यते, समासकाले विभक्तेः लोपः भवति। अतः पदसंज्ञा अस्ति शश इत्यस्य। अतः इदानीं झलां जशोन्ते इति सूत्रेण षकारस्य स्थाने डकारः षड् नवतिः इदानीं पुनः पदान्तात् टवर्गात् डकारः पदस्य अन्ते अस्ति। पदान्तात् टवर्गात् परस्य स्तोः ष्टुः न स्यात् इति उच्यते चेत् अत्र नकारः अस्ति, तवर्गे अन्तर्भवति, अतः ष्टुत्वं न स्यात्। किन्तु अत्र ष्टुत्वम् इष्टम्, अतः अनाम्नवति नगरीणाम् इत्युक्तम्। नवति शब्दस्य यः नकारः तस्य ष्टुत्वं भवत्येव। अतः ष्टुत्वे कृते नवतिः इति रूपं सिद्ध्यति। इदानीं यरः अनुनासिके अनुनासिकः वा इति सूत्रेण डकारस्य स्थाने नकारे आदिष्टे षण्णवतिः इति रूपम्। अस्तु, तृतीयम् उदाहरणं नगरी शब्दस्य उदाहरणं षण्णगर्यः। अत्र तु समासः नास्ति, अतः षड् नगर्यः पदद्वयं, षड् इत्येकं पदं, प्रथमाविभक्तिः एकवचनं, नगर्यः इत्यपि प्रथमाविभक्तिः बहुवचनं, नगर्यः इत्यपि बहुवचनं, नगर्यः। इदानीं पदान्तात् टवर्गात् डकारः पदस्य अन्ते अस्ति, परस्य स्तोः नकारस्य ष्टुः न स्यात् इति ष्टुत्वनिषेधः प्राप्तः। किन्तु नगरी शब्दस्य नकारस्य ष्टुत्वं भवति इति उक्तत्वात् अत्र ष्टुत्वे कृते नकारः नगर्यः। ततः यरः अनुनासिके अनुनासिको वा इति सूत्रेण डकारस्य स्थाने नकारे षण्णगर्यः इति रूपम्। अस्तु, एवञ्च न पदान्ताट्टोः अनाम् इत्युक्तं, तत्र किञ्चित् वार्तिकं पठितम्। अनाम् नवति नगरीणाम् इति वाच्यम् इति। अतः नाम शब्दस्य नकारस्य, नवति शब्दस्य नकारस्य, नगरी शब्दस्य नकारस्य च ष्टुत्वं भवति, अन्यत्र ष्टुत्वं न भवति इति उक्तम्। अग्रिमं सूत्रं तोः षि इति। तोः इति षष्ठी, षि इति सप्तमी, अतः तवर्गस्य षकारे परे न ष्टुत्वम् इत्यर्थः। उदाहरणं सन् षष्ठः इति दत्तं। सन् षष्ठः तवर्गात् नकारः तवर्गे अन्तर्भवति, तवर्गात् षकारे परे ष्टुत्वं नास्ति, नकारस्य स्थाने टवर्गस्य पञ्चमः वर्णः नकारः न भवति, अतः सन्षष्ठः इति रूपं सिद्ध्यति। सन्षष्ठः इत्यत्र समासः नास्ति, सन्षष्ठः। कथं षष् शब्दस्य प्रथमा द्वितीया उदाहरणात् पदसंज्ञा भिन्ना। अत्र पदसंज्ञा किमर्थम् अन्येन सूत्रेण इति चेत् षण्णवतिः इत्यत्र समासः वर्तते। षण्णाम् इति समासः न, षण्णाम् इति षष्शब्दस्य षष्ठी भक्तिः।
षष्ठी विभक्तिः षण्णाम् इति रूपम्। षट्शब्दस्य प्रातिपदिकसंज्ञा अस्ति, पदसंज्ञा न भवति। सुप्तिगन्तं पदम् इति सूत्रेण पदसंज्ञा नास्ति। सुप्रत्यये योजिते पदसंज्ञा भवति। सुप्रत्यये योजनात् प्राक् सुप्रत्यये परे सुप्तिगन्तं पदम् इति सूत्रेण पदसंज्ञा वक्तुं न शक्यते। अतः अन्यत् सूत्रं वर्तते, तेन पदसंज्ञा इति उक्तं। कुत्र? षण्णाम् इत्यत्र। षण्णवतिः इत्यत्र तु इदं समस्तं पदमस्ति, समासः वर्तते। समासः पदयोः एव भवति, पदसंज्ञा भवेदेव, तत् सुबन्तं भवेदेव, अन्यथा समासः एव न भवति। अतः तत्र सुप्तिगन्तं पदम् इत्यनेनैव पदसंज्ञा। तत्र स्वादिषु इत्यादिकं नापेक्षितं, सुबन्तयोः एव समासः भवितुमर्हति इत्यतः तत् सुबन्तमेव। अतः षण्णवतिः इत्यत्र सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा इत्युक्तं। षण्णाम् इत्यत्र तेन सूत्रेण पदसंज्ञा न भवति, यतः तत् सुबन्तं न। सुप्रत्यये परे षष् इत्यस्य पदसंज्ञा अपेक्षिता, अतः अन्येन सूत्रेण स्वादिषु असर्वनामस्थाने इत्यनेन पदसंज्ञा इत्युक्तम्। अस्तु, यत्र सुप्तिगन्तं पदम् इत्येव वक्तुं शक्यते तत्र तेनैव भवति। यत्र तेन सूत्रेण पदसंज्ञा न भवति किन्तु पदसंज्ञा अपेक्षिता प्रक्रियार्थं, तत्र अन्येन सूत्रेण पदसंज्ञा आनीयते। अस्तु, अग्रिमं सूत्रं झलां जशोन्ते इति। इदं सूत्रं सन्धिप्रकरणे अस्माभिः पठितम्, अतः एव अत्र सूत्रसंख्या 84 इति दत्तमस्ति। नाम इदानीं 115 तोषि सिद्धान्तकौमुद्यां 115 सूत्रसंख्या, सिद्धान्तकौमुद्यां 84 एवञ्च पूर्वं सन्धिप्रकरणे अस्ति इदं सूत्रम् इत्यर्थः। तस्य वृत्तिः तत्रैव अस्ति, अतः पुनः अत्र वृत्तिः न दत्ता, किन्तु हल् सन्धि सम्बद्धम् इदं सूत्रम् इत्यतः उदाहरणं केवलं दत्तम्। वागीशः इति एकम् उदाहरणं। वाचः ईशः वागीशः समस्तं पदम्। एवञ्च अत्र वाच् इति शब्दः, वाच् ईशः, तस्य स्थाने गकारः भवति, चवर्गस्य स्थाने कवर्गस्य आदेशः भवति पदस्य अन्ते। अतः एव वाच् शब्दस्य प्रथमाभक्तौ एकवचने वाक् इति रूपं। वाक्, वाचौ वाचः, चवर्गस्य स्थाने कवर्गस्य वर्णः आदिश्यते। चकारः अस्ति, कवर्गस्य प्रथमः वर्णः वाक्, वाक् ईशः। इदानीम् इदं सूत्रं प्रवर्तते। झलां जशः अन्ते, अन्ते पदस्य इति अनुवृत्तं, पदस्य अन्ते एवञ्च पदान्ते, पदान्ते झलां जशः स्युः। वाक् इति पदं, किमर्थम्? अत्र समासः अस्ति, अतः पदयोः एव समासः भवति, तस्मात् पदसंज्ञा अस्ति। पदान्ते ककारः वर्तते, पदान्ते झलां, ककारः झल् प्रत्याहारे अन्तर्भवति। झलां जशः स्युः, जश् इत्यनेन वर्गस्य तृतीयः वर्णः उच्यते। ज ब ग ड द वर्गस्य तृतीयः वर्णः। अतः ककारस्य स्थाने तस्य वर्गस्य तृतीयः वर्णः कः? कवर्गस्य तृतीयः वर्णः ककारः, सः आदिश्यते। अतः वाग् ईशः वागीशः इति रूपम्। च पदान्ते, वाक् इति पदं, पदान्ते झलां, ककारः झल् वर्णः, झलां जशः वर्गस्य तृतीयः वर्णः गकारः भवति। एवं द्वितीयम् उदाहरणं चिद्रूपम् इति। चित् रूपम्। अत्रापि चित् इत्यस्य पदसंज्ञा वर्तते, अतः पदान्ते झलां, तकारः झल्, झलां जश्, कवर्गस्य
तृतीयः वर्णः दकारः आदिश्यते चिद् रूपं चिद्रूपम् इति सिद्ध्यति। एवं बहुत्र अयं सन्धिः भवति। छलां उदाहरणार्थं महत् यशः महद्यशः, जगत् गुरुः जगद्गुरुः, षड् दर्शनानि षड् दर्शनानि, एवं षड्विधं षकारस्य अनेन सूत्रेण डकारः षड्विधं सूत्रलक्षणम्। एवं सत् आचारः सदाचारः, सत् गुणः सद्गुणः, बालात् अपि बालादपि, जगत् रक्षकः जगद्रक्षकः। एवं बहुत्र अस्य सूत्रस्य प्रयोजनं वर्तते। अस्तु, ततः अग्रिमं सूत्रं यरः अनुनासिके अनुनासिकः वा। सूत्रस्य उदाहरणम् अस्माभिः पूर्वं दृष्टं, षण्णाम् इत्यादौ। अर्थं पश्यामः। यरः पदान्तस्य यरः अनुनासिके सप्तमी अनुनासिके परे अनुनासिकः प्रथम अनुनासिकः भवति। वा इत्यस्ति, अतः विकल्पेन च वृत्तिः यरः पदान्तस्य अनुनासिके परे अनुनासिकः वा स्यात् विकल्पेन भवति। उदाहरणम् एतन्मुरारिः इति वर्तते। अतः एतद् मुरारिः पदान्तस्य यरः, अत्र दकारः वर्तते। एतद् इत्यस्य पदसंज्ञा अस्ति। एवञ्च पदान्तस्य यरः दकारस्य अनुनासिके परे मकारः अनुनासिकः, अनुनासिके परे अनुनासिकः दकारस्य स्थाने अनुनासिकः, तस्य वर्गस्य पंचमः वर्णः अर्थात् नकारः अनुनासिकः भवति। विकल्पेन अनुनासिकः भवति चेत् एतन्मुरारिः इति रूपम्, अनुनासिकः न भवति चेत् एतद् मुरारिः इति रूपम्। अस्तु, एवं अस्य अपि सूत्रस्य बहूनि उदाहरणानि प्राप्यन्ते। उदाहरणम् अन्यत् जगन्नाथः इत्यस्ति। जगत् शब्दः, जगत् नाथः। इदानीं प्रक्रिया कथं कर्तव्या इति चेत् इदं सूत्रं यरः अनुनासिके अनुनासिको वा इति सूत्रम् अष्टमे अध्याये चतुर्थे पादे 45तमम्। एतस्मात् सूत्रात् पूर्वमेव झलां जशोन्ते इति सूत्रमस्ति। तत्सूत्रं द्वितीये पादे अस्ति अष्टमे अध्याये। अतः पूर्वं झलां जशोन्ते इति सूत्रं प्रवर्तनीयम्। अतः तकारस्य स्थाने आदौ दकारः लेखनीयः। जगद् नाथः, इदानीम् अनेन सूत्रेण दकारस्य स्थाने नकारः जगन्नाथः इति रूपम्। यद्यपि तकारस्य साक्षात् नकारः क्रियते चेदपि रूपभेदः कोऽपि न ज्ञायते, किन्तु अत्र त्रिपाद्याम् एतानि सूत्राणि वर्तन्ते, ततः क्रमशः एव सूत्राणां प्रवृत्तिः भवति।
अतः तकारः तस्य स्थाने धकारः ततः एव नकारः। एवं षण्मुखः इत्यत्रापि षड्मुखः डकारस्य स्थाने अनेन सूत्रेण नकारे षण्मुखः इति रूपम्। अस्तु, इदानीं कश्चन विचारः अत्र। चतुर्मुखः इति एकम् उदाहरणं स्वीकृतम्। चतुर्मुखः पदान्तस्य यरः रेफः वर्तते, समस्तं पदम्, अतः पदसंज्ञास्ति रेफस्य। पदान्तस्य यरः अनुनासिके परे मकारः अनुनासिकः, अनुनासिकः स्यात्। अतः रेफस्य स्थाने अनुनासिकः भवति उत न इति प्रश्नः। अनुनासिकः चेत् कः वर्णः भवेत्? रेफः ऋटुरषाणां मूर्ध, अतः रेफस्य उच्चारणस्थानं मूर्ध। तस्य स्थाने अनुनासिकः चेत् टवर्गस्य पञ्चमः वर्णः भवेत्, ट ठ ण। नकारः भवेत् उच्चारणस्थानसाम्यात्। इदानीं नकारः भवति उत न? रूपे तु न दृश्यते, चतुर्मुखः इत्येव, चतुर्ण् इति तु प्रयोगः नास्ति। किमर्थं न भवति तर्हि इति कश्चन प्रश्नः। अतः उत्तरं वदन्ति, अन्यदेकम् उदाहरणं स्वीकुर्मः, तदा उत्तरं स्पष्टं भवति। चतुर्मुखः, द्वितीयम् उदाहरणं षण्मुखः। षड् मुखः, अत्र अपि पदान्तस्य यरः डकारः पदान्ते अस्ति, अनुनासिके परे मकारः अनुनासिकः, अनुनासिकः भवति। डकारस्य स्थाने अनुनासिकः चेत् नकारः। षण्मुखः इति रूपं सिद्ध्यति। अत्र डकारस्य उच्चारणस्थानं ऋटुरषाणां मूर्धा इत्युक्तम्, अतः डकारस्य उच्चारणस्थानं मूर्धा। एवं नकारस्यापि उच्चारणस्थानं मूर्धा। पुनश्च डकारः डकारस्य स्पृष्टः प्रयत्नः, यदि स्मरन्ति पूर्वम् अस्माभिः प्रयत्नाः दृष्टाः, क ख ग घ ङ च छ ज छ ञ इति वर्गे वर्णाः सन्ति, कवर्गः चवर्गः टवर्गः, एतेषां स्पृष्टः प्रयत्नः इत्युक्तम्। अतः डकारः अपि वर्गे विद्यमानः वर्णः, नकारः अपि वर्गे विद्यमानः वर्णः, तस्मात् उभयोः अपि स्पृष्टः प्रयत्नः। स्पृ इति लिखामि। एवञ्च डकार नकारयोः स्थानं मूर्धा, डकार नकारयोः प्रयत्नः स्पृष्टः। अतः प्रयत्नसाम्यमस्ति, स्थानसाम्यमस्ति द्वयोः अपि। डकार नकारयोः उच्चारणस्थानं समानं, प्रयत्नः अपि समानः। इदानीम् अत्र पश्यामः, रेफः वर्तते, रेफस्य स्थाने कः वर्णः भवेत् इत्युक्तं नकारः भवेत्। यदि भवेत् नकारः एव, अन्यः कोऽपि भवितुं नार्हति। अतः रेफस्य स्थानं मूर्धा, नकारस्य स्थानमपि मूर्धा, अत्र समानमस्ति। इदानीं प्रयत्नः, नकारस्य प्रयत्नः स्पृष्टः, इदानीं दृष्टम् अस्माभिः। रेफस्य स्पृष्टः प्रयत्नः न। किमर्थं? सः वर्गे विद्यमानः वर्णः नास्ति, वर्गीयवर्णं न, अतः स्पृष्टः यत्नः नास्ति। ईषत् स्पृष्टम् अन्तःस्थानाम् इति ईषत् स्पृष्टप्रयत्नः।
ईषत् स्पृष्ट एवञ्च रेफणकारयोः स्थानं समानं प्रयत्नः समानः नास्ति डकार नकारयोः स्थानमपि समानं प्रयत्नः अपि समानः रेफणकारयोः स्थानं समानं प्रयत्नः समानः नास्ति अतः किमुच्यते अत्र इति चेत् अन्तरतमः कश्चन वर्तते डकारस्य नकारः अन्तरतमः भवति किन्तु रेफस्य नकारः अन्तरतमः न अत्यन्तं सदृशः न किमर्थं प्रयत्नसाम्यं नास्ति केवलं स्थानसाम्यं यरोनुनासिके अनुनासिको वा इति सूत्रस्य स्थानप्रयत्नाभ्याम् अन्तरतमे प्रयोजनमस्ति षण्मुखः इत्यत्र स्थानेनापि सादृश्यमस्ति प्रयत्नेनापि सादृश्यमस्ति तादृशे तादृशं किञ्चित् उदाहरणं वर्तते यरोनुनासिके अनुनासिको वा इति सूत्रस्य अतः अत्यन्तम् अन्तरतमः कश्चन वर्तते सूत्रस्य उदाहरणभूतः अतः तादृशं किञ्चित् उदाहरणम् अस्य सूत्रस्य वर्तते इत्यतः यस्मिन् उदाहरणे स्थानप्रयत्नाभ्यां सादृश्यं नास्ति तादृशे उदाहरणे इदं सूत्रं न प्रवर्तते चतुर्मुखः इत्यत्र स्थानसादृश्यमस्ति प्रयत्नसादृश्यं नास्ति स्थानप्रयत्नाभ्यां सदृशं किञ्चित् उदाहरणं भवितुमर्हति स्थानप्रयत्नाभ्यां सादृश्यं यत्र अस्ति तादृशं किञ्चित् उदाहरणं सूत्रस्य वर्तते अतः एतादृशम् उदाहरणं वर्तते इत्यतः यत्र स्थानप्रयत्नाभ्यां सादृश्यं नास्ति तादृशे उदाहरणे इदं सूत्रं न प्रवर्तते यदि उदाहरणमेव न स्यात् स्थानप्रयत्नाभ्यां सादृश्यं यत्र तादृशम् उदाहरणमेव नास्ति चेत् तदा वक्तुं शक्यते चतुर्मुखः इत्यत्र प्रवर्तते इति वक्तुं शक्येत किन्तु तादृशी स्थितिः इदानीं नास्ति अतः चतुर्मुखः इत्यत्र इदं सूत्रं न प्रवर्तते तदेव अत्र उक्तं स्थानप्रयत्नाभ्याम् अन्तरतमे स्थानेन प्रयत्नेन च अन्तरतमे स्पर्शे स्पर्शः अत्र डकारः अपि स्पृष्टः वर्णः अर्थात् स्पर्शः प्रयत्नः एवञ्च नकारस्यापि स्पर्शः प्रयत्नः अतः एव स्पृष्टः इत्युक्तम् अतः स्थानप्रयत्नाभ्याम् अन्तरतमे चरितार्थः विधिः अयं यरोनुनासिके अनुनासिको वा इति विधिः एतादृशे उदाहरणे चरितः अर्थः तस्य अर्थः प्रयोजनं प्राप्तमस्ति स्थानप्रयत्नाभ्याम् अन्तरतमे अस्य सूत्रस्य प्रयोजनं वर्तते अतः अयं विधिः रेफे न प्रवर्तते किमर्थम् अत्र स्थानसादृश्यमस्ति किन्तु प्रयत्नसादृश्यं नास्ति तस्मात् चतुर्मुखः इत्यत्र णत्वं न भवति स्पष्टं वा इदं सदृशः भवति वा ऋकारः ऋकारस्य सदृशः ऋकारस्य अनुनासिकः वर्णः कोऽपि नास्ति अनुनासिकः रेफः इति कश्चन नास्ति अतः कश्चन अन्यः अनुनासिकः वर्णः भवेत् किन्तु यः कोऽपि भवतु स्थानप्रयत्नाभ्यां सदृशः भवितुं नार्हति
रे ऋकारस्य ऋकारः स्वरवर्णः भवति वा स्वरवर्णोऽपि न भवति सोऽपि एतादृशः ईशस्पृष्ट अनुनासिकः यरः ऋकारः ऋकारः भवति वा ऋकारः अपि न भवति वस्तुतः स्वरवर्णः अपि अत्र भवितुं नार्हति अस्तु एवञ्च स्थानप्रयत्नाभ्याम् अन्तरतमे स्पर्शे चरितार्थविधिः अयं रेफे न प्रवर्तते इत्युक्तं चतुर्मुखः इति उदाहरणं दत्तम् अस्तु अत्र प्रायः समापयामः इतोपि किञ्चिदस्ति तत् पुनः अत्र विवरणं देयमस्ति अतः कथं तर्हि मदोदग्राहककुद्मन्तः इति यवादिगणेदकारनिपातनात् इति किञ्चित् वाक्यं वर्तते तस्य विवरणं देयं भवति अत्र समापयामः ष्टुत्वविषये उक्तं ततः अनुनासिकः यदोनुनासिके अनुनासिको वा इति सूत्रं दृष्टं तत्र कश्चन विशेषः उक्तः चतुर्मुखः इत्यादौ रेफस्य स्थाने इदं सूत्रम् अनेन सूत्रेण कश्चन आदेशः न भवति अस्तु मङ्गलम् मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।